मधुवादारुदायते मधुक्षरविदवामार्गेण सुतोमलगम् नमो स्वनन्दाय सहस्रमूर्ते सहस्रपादाक्षितोरुमावे सहस्रनाम्येभ्यो योर्वार्तिकसंयुतं विशेषां देवानाम् अर्चनं सम्पूर्णम् अस्मदनुकोंडि यजमानस्य मातरं कमलम्म अस्मदनुकोंडि यजमानस्य मातरं पद्मनूरि गोत्रं कमलम्म गंगम्म नागम्म गंगम्म गंगम्म नागम्म गंगम्म नागम्म आगतं सुस्वागतं चन्द्रोदेवी रविष्टयापो भवन्तु दयेषु रविश्रवन्तुनः चन्द्रो रविश्रवन्तुनः गन्धद्वाय गन्धद्वारान्दुराधर्षा नित्यपुष्टाङ्करीषणीम् ईश्वरीं सर्वभूतानां स्वामियोपक्वये श्रियं निजिरायि शुक्तमसि ज्योतिरसि तेजोसि देवोत्सवितोत्तना तच्चित्रेण पवित्रेण वसो सूर्यशरति तेररायि मधुवातारुदायते मधुक्षरन्सिन्धवामाद्वेर्न सन्तोषति मधुन सन्तोषि नूडगिजरु विरोधदेव सोमत्योगो समोदेव निर्मित्राक्षतानि दीर्याग्निरु नमो स्वनन्ताय सहस्रभूते सहस्रपादाक्षिरोरुबाहवे सहस्रनाम्ने पुरुषाय साक्षिते सहस्रकोटि युगधारिणे नमः मण्यदेवाय गो ब्राह्मणैदाय जगद्विदाय कृष्णाय गोविन्दाय नमो नमः नूरविन्दरु यजमानस्य यजमानिमातु अर्चनं सम्पूर्णम् पीठ्यं पावनाशनं प्राणायाममिदं प्रोक्तं ऋषिभिः ॐ ओमापोज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरो साध्यं కానీ गंधं పెట్టండి గంధద్వారాంధ్రా దక్షాన్ నిత్యపుష్టాంగరీ జనిజనిజని पस्पुनूरि गोत्रं कमलम्म गंगम्म नागम्म नागम्म पदायिनां प्रथम द्वितीय तृतीय रूपाणां वसु रुद्र आदित्यादि रूपाणां आसनं कुशासनं आशुतो धर्मोऽपि आपः निलुवति धर्मोऽपि आपः मूलगिजनित्य उदीरता मम उत्परासः उन्मध्यमा पित मातरोहवेषु निलुवति गंधं दिलोसिदेव सोमत्योगो समोदेव विलाक्षदामि वीर्या तुलसीजलभृङ्गी राजपत्राणि पूज्य अष्टार्यै सम्पूर्णार्चनमस्तु ओम भू नमः भुव नमः सुव नमः काशी विश्वेश्वराभ्यां नमः काशी विश्वेश्वराभ्यां नमो नमः काशी विश्वेश्वराभ्यां नमः सव्यंगंडी काशी विश्वेश्वर बराबर काशी विश्वेश्वराभ्यां नमः कुलचे मीद वेट्टुंडि एडम चेय्यि किंद वेट्टुंडि अस्मतनु यजमानस्य मातरं मातरं कृताख्य आमश्राद्धेन पुरोर्व आर्थिक संहित विश्वेश देवानाम् इदम् आमं सपरिकरं सविञ्जनं सताम्बूलं सदक्षिणापूर्वकम् आमं ब्रह्म अहं च ब्रह्म भोक्ता च ब्रह्म मनोसंकल्पित वटेच्छायम् इदम् आमं सपरिकरं सविञ्जनं सताम्बूलं सदक्षिणापूर्वकं पुरोर्व आर्थिक विश्वेश काशी विश्वेश्वराभ्यां नमो नमः अनुनिर्णितार काशी विश्वेश्वराभ्यां नमः काशी विश्वेश्वराभ्यां नमः काशी विश्वेश्वराभ्यां नमः ఎడమ చెయ్యి మీద పెట్టుకోండి కుడి చెయ్యి కింద పెట్టుకోండి అస్మద్ అనుకోండి యజమానస్య మాతరం కమలమ్మ పసుపునూరి గోత్రం కమలమ్మ గంగమ్మ నాగమ్మ పదాయినాం प्रथम द्वितीय तृतीय रूपाणां वसु रुद्र आदित्य रूपाणां इदम् आमं सपरिकरं सव्यञ्जनं सताम्बूलं सदक्षिणापूर्वकम् इदम् आमम् अमृतरूपेण सम्पत्यतां कव्यं आमं नमः
आमं ब्रह्म अहं च ब्रह्म भोक्ता च ब्रह्म मनोसङ्कल्पितवटेच्छायमिदमिदमामृतरूपेण सम्पत्तां कव्यमुटिको भवन्तु आश्यां विश्वेश्वरपा दत्तपक्षेति भवन्तो बिन्दु गयेयं गयेयं गयाश्राद्धवरितसिद्धिरस्तु श्राद्धसंरक श्रीमहाविष्णोस्वरूपाय ओम भूर्भुवः भुवनमः सुवनमः काशी विश्वेश्वराभ्यां नमः। इदं विष्णुरूपचक्रमे मेधा निपते पदन्तमूढमस्तभागं सुरे शङ्खचक्रगदाधराय लक्ष्मीसमेताय अक्षयतृप्त्यर्थं श्राद्धसंरक्षक श्री महाविष्णुस्वरूपाय उभाभ्यां ब्राह्मणेभ्यो नमः। आमदानं तुभ्यमन्तं प्रदते नमः। आमब्रह्म आञ्चब्रह्म भोक्ताञ्ब्रह्म मनोसङ्कल्पितवटेच्छाजमिदमिदमामृतम् अमृतरूपेण सम्प्रदां काव्यं नमः। काश्यां विश्वेश्वरपा दत्तभक्तेति भवन्तो भवन्तु काश्यां विश्वेश्वरपा दत्तभक्तेति भवन्तु। पञ्चक्षेत्रयां क्षेत्रं कोशमेकं दयां यत्र यत्र स्मरिष्यन्ति मातॄणां दत्तमक्षयम् ईशान विष्णुकमलासन कार्तिकेय वन्नित्रजाग्निकौञ्चामरेन्द्र कलशोद्यो कश्यपानां पादान् नमामि सततम्। अस्मदनुकोण्डि यजमानस्य मातु पितामही यजमानस्य मातुपितामही मातुप्रपितामहेभ्यः तृप्तो वरदो भव इति गयेयं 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 गयाश्राद्ध परित सिद्धिरस्तु।